ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ षट्त्रिंशोऽध्यायः। श्रीशुक उवाच अत तर्यागतो गोष्ठम् अरिष्टो वृषभासुरः महिं महाककुत्कायः कम्पयन् कुरवीक्षतां रम्भमानः करतरं पदाच विलिकन्महीम् उद्यम्य पुच्छं वप्राणि विषानाग्रेण चोद्धरन् किञ्चित् चकृन्मुञ्चन् मूत्रयन् स्तब्धलोचनः यस्य निर्राधितेनाङ्ग निष्ठुरेण गवां नृणां पतन्त्यकालतो गर्भाः स्रवन्ति स्म भयेन वै निर्विशन्ति घनायस्य ककुध्यचलशङ्कयां तं तीक्ष्णशृङ्गम् उद्वीक्ष्य गोप्यो गोपाश्च तत्र सुः पशवो दुद्रुभोर्भीता राजन् सन्त्यज्य गोकुलं कृष्ण कृष्णेति ते सर्वे गोविन्दं शरणं ययुः भगवानपि तद्वीक्ष्य गोकुलं भयविद्रुतं मा भैष्टेति गिराश्वास्य वृषासुरमुपाह्वयत् गोपालै पशुभिर्मन्द त्रासितैः किमसत्तम बलदर्पहाहं दुष्टानां द्वद्विधानां दुरात्मनाम् इत्यास्फोट्याच्युतोरिष्टं तलशब्देन कोपयन् सख्युरंसे भुजाभोगं प्रसार्यावस्थितो हरिः सोऽप्येवं कोपितोरिष्टः कुरेनावनिमुल्लिकन् उद्यत्पुज्जभ्रमन्मेघः क्रुद्धः कृष्णम् उपाद्रवत् अग्रण्यस्तविषानाग्रह स्तब्धाश्रुग्लोचनोच्युतं कटाक्षिज्ञाध्रवत्तूर्णम् इन्द्रमुक्तोषनिर्यता गृहीत्वा शृङ्गयोस्तं वा अष्टादशपदानि सह प्रत्यपोवाह भगवान् गजः प्रतिगजं यथा कोपविद्धो भगवता पुनरुत्थाय सत्वरः आपतत्स्विन्न सर्वाङ्गो निःश्वसन् क्रोधमूर्छितः तमापदन्तं स निगृह्य शृङ्गयोः पदा समाक्रम्य निपात्य भूतले निष्पीडयामास यथार्ध्रमम्भरं कृत्वा विषाणेन जघान सोपतत् अश्रुग्मन्मूत्रशकृत् समुत्सृजन् क्षिपंश्च पादानवस्थिते क्षणः जगामकृच्छ्रं निरुतेरतक्षयं पुष्पैः किरन्तो हरिमीडिरे सुराः एवं ककुद्मिनं हत्वा स्तूयमानस्वजातिभिः विवेशगोष्ठं सबलो गोपीनां नयनोत्सवः अरिष्टे निगते दैत्ये कृष्णेनाद्भुतकर्मणा कंसायाताः भगवान् नारदो देवदर्शनः यशोदायाः सुतां कन्यां देवक्याः कृष्णम् एव च रामं च रोहिणीपुत्रं वसुदेवेन बिभ्यता न्यस्तौ स्वमित्रे नन्दे वै याभ्यां ते पुरुषा हताः निशम्य तद्भोजपतिः कोपात् प्रचलितेन्द्रियः निशातमसिमाधत्त वसुदेव जिगांसया निवारितो नारदेन तत्सुतो मृत्युमात्मनः ज्ञात्वा लोहमयै पाशैः बबन्धः सह भार्यया प्रतियाते तु देवर्षौ
कंसाभाष्यकेशिनं प्रेषयामास हन्येतां भवता रामकेशवौ ततो मुष्टिकचाणूर शलतोषलकादिकान् अमात्यान् हस्तिपांश्चैव समाहूयाग भोजराट् भो निशम्यतां एतद् वीरचाणूरमुष्टिकौ नन्दौ व्रजे किलासाते सुता वानकदुन्दुभेः रामकृष्णौ ततो मह्यं मृत्युः किल निदर्शितः भवद्भ्यां इह सम्प्राप्तो हन्येतां मल्ललीलया मञ्चाः क्रियन्तां विविधा मल्लरङ्गपरिश्रिताः पौराजानपदाः सर्वे पश्यन्तु स्वैरसंयुगम् महामात्रत्वया भद्र रङ्गद्वार्युपनीयतां द्विपः कुवलया पीडो जहितेन ममाहितो आरभ्यतां धनुर्यागः चतुर्दश्यां यथाविधि विशसन्तु पशून्मेध्यान् भूतराजाय मीडुषे इत्याज्ञाप्यार्थतन्त्रज्ञ आहूय यदुपुङ्गवं गृहीत्वा पाणिना पाणिं ततो अक्रूरमुवाचः भो दानपते मह्यं क्रियता मैत्रमादृतः नान्यस्त्वत्तो हिततमो विद्यते भोजवृष्णिषु अतस्त्वामाश्रितः सौम्य कार्यगौरवसाधनं यतेन्द्रो विष्णुमाश्रित्य स्वार्थमध्यगमद्विभुः गच्छनन्दव्रजं तत्र सुता वानकदुन्दुभेः आसाते ताविहानेन रतेनानयमाचिरं निसृष्टः किल मे मृत्युः देवैर्वैकुण्ठसंश्रयैः तावानय समं गोपैः नन्दाध्यैः साभ्युपायत्नैः घातयिष्यैहानीतौ कालकल्पेन हस्तिना यदि मुक्तौ ततो मल्लैः घातये वैद्युतोपमैः तयोर्निगतयोस्तप्तान् वसुदेवपुरोगमान् तद्बन्धुन् निहनिष्यामि वृष्णिभोजदशार्हकान् उग्रसेनं च पितरं स्थविरं राज्यकामुकं तद्भ्रातरं देवकं च ये चान्ये विद्विषो मम ततश्चैषा महीमित्र भवित्री नष्टकण्टका जरासन्धो मम गुरुः विविधोदयितः सखा शम्बरो नरको बाणो मय्येव कृतसौहृदाः तैरहं सुरपक्षीयान् हत्वा भोक्ष्ये महीं नृपान् एतज्ज्ञात्वानय क्षिप्रं रामकृष्णाविहार्भकौ धनुर्मकनिरीक्षार्थं द्रष्टुं यदुपुरश्रियम् अक्रूर उवाच राजन्मनीषितं सद्र्यक् तव स्वावद्यमार्जनं सिद्ध्यसिद्ध्यो समं कुर्याद् दैवं हि फलसाधनं मनोरथान् करोत्युच्चैः जनो दैवहतानपि यज्यते हर्षशोकाभ्यां तथाप्याज्ञां करोमि ते श्रीशुक उवाच एवमादिश्य चाक्रूरं मन्त्रिणश्च विसृज्य सः प्रविवेश गृहं कंसः तदाक्रूरस्वमालयम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूररसम्प्रेषणं नाम 36 ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।
ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ 37 श्रीशुक उवाच। केशीतूकं सप्रहितः कुरैर्महीं महाहयो निर्जरयन्मनोजवः सटावधूताभ्रविमानसङ्कुलं कुर्वन्नभोहेषितभीषिता किलः विशालनेत्रो विकटास्य कोटरो बृहद्गलो नीलमगाम्बुदोपमः दुराशयः कंसहितं चिकीर्षुः व्रजं सनन्दस्य जगामकम्पयन् तं त्रासयन्तं भगवान् स्वगोकुलं तद्धेशितैर्वालविघूर्णिताम्बुदम् आत्मानमाजो मृगयन्तमग्रणीः उपाह्वयत्स व्यनधन् मृगेन्द्रवत् स तं निशाम्याभिमुखो मुखेनकं पिबन्निवाभ्यद्रवदद्यमर्षणः जघानपद्भ्यामरविन्दलोचनं दुरासदश्चण्डजवोद्धुरत्ययः तद्वञ्चयित्वा तमदोक्षजोरुषा प्रगृह्य दोर्भ्यां परिविद्य पादयोः सावज्ञमुत्सृज्य धनुःशतान्तरे यतोरगं तार्क्ष्यसुतो व्यवस्थितः सलब्धसंयः पुनरुत्थितोरुषा व्यादाय केशीतरसा पतद्हरिं सोऽप्यस्य वक्त्रे भुजमुत्तरं स्मयन् प्रवेशयामास यतोरगम्भिले दन्तानिपेतुर्भगवद्भुजस्पृशः ते केशिनस्तप्तमयस्पृशो यथा बाहुश्च दद्देहगतो महात्मनो यतामयः संववृधे उपेक्षितः समेधमानेन स कृष्णबाहुना निरुद्धवायोश्चरणांश्च विक्षिपन् प्रस्विन्नगात्रः परिवृत्तलोचनः पपातलेण्डं विसृजन् क्षितो व्यसुः तद्देहतः कर्कटिकापलोपमाध्ये व्यसोरपाकृष्य भुजं महाभुजः अविस्मितो यत्नहतारिरुत्समयैः प्रसूनवर्षैर्दिविषद्भिरीडितः देवर्षिरुपसङ्गम्य भागवतप्रवरो नृप कृष्णमक्लिष्टकर्माणं रहस्येतदभाषत कृष्ण कृष्णा प्रमेयात्मन् योगेश जगदीश्वर वासुदेवाखिलावास सात्वतां प्रवर प्रभो त्वमात्मा सर्वभूतानां एको ज्योतिरिवैदसां गूढो गुहाशयः साक्षी महापुरुष ईश्वरः आत्मनात्माश्रयः पूर्वं मायया ससृजे गुणान् तैरिदं सत्यसङ्कल्पः सृजस्यस्य वसीश्वरः सत्वं भूधरभूतानां दैत्यप्रमथरक्षसाम् अवतीर्णो विनाशाय सेतूनां रक्षणाय च दिष्ट्या ते निहतो दैत्यो लीलयायं हयाकृतिः यस्य हेषितसन्त्रस्ताः त्यजन्त्यनिमिषाधिवं चाणूरं मुष्टिकं चैव मल्लानन्यांश्च हस्तिनं अंसं च निहतं द्रक्ष्ये परश्वो हनिते विभो तस्यानुशङ्कयवन मुराणां नरकस्य च पारिजातापहरणम् इन्द्रस्य च पराजयम् उद्वाहं वीरकन्यानां वीर्यशुल्कादिलक्षणं नृगस्य मोक्षणं शापाद् द्वारकायां जगत्पते स्यमन्तकस्य च मनेः आधान्नं सह भार्यया मृतपुत्रप्रदानं च
ब्राह्मणस्य स्वधामतः पौण्ड्रकस्य वधं पश्चात् काशीपुर्याश्च दीपनं दन्तवक्त्रस्य निधनं चैध्यस्य च महाक्रतौ यानि चान्यानि वीर्याणि द्वारकामावसन् भवान् कर्ता द्रक्ष्याम्यहं तानि गेयानि कविभिर्भुवि अत ते कालरूपस्य क्षपयिष्णोरमुष्य वै अक्षौहिणीनां निधनं द्रक्ष्याम्यर्जुनसारथेः विशुद्धविज्ञानघनं स्वसंस्थया समाप्तसर्वार्थममोघवाञ्छितं स्वतेजसा नित्यनिवृत्तमाया गुणप्रभागं भगवन्तमीमहि त्वां ईश्वरं स्वाश्रयमात्ममायया विनिर्मिताशेषविशेषकल्पनं क्रीडार्थमध्यात्ममनुष्यविग्रहं नतोऽस्मि दुर्यं यदुवृष्णिसात्वतां श्रीशुक उवाच एवं यदुपतिं कृष्णं भागवतप्रवरो मुनिः प्रणिपत्याभ्यनुज्ञातो ययौ तद्धर्षणोत्सवः भगवानपि गोविन्दो हत्वा केशिनमाहवे पशून् पालयत्पालैः प्रीतैर्व्रजसुखावहः एकधा ते पशून् बालाः चारयन्तोद्रिसानुषु चक्रुर्निलायनक्रीडाः चोरपालापदेशतः तत्रासन् कतिचिच्चोराः पालाश्च कतिचिन्नृप मेषयिताश्च तत्रैके विजहृरकुतो भयाः मयपुत्रो महामायो व्योमो गोपालवेषदृक् मेषायितानपोवाह प्रायश्चोरायितो बहुन् गिरिदर्यां विनिक्षिप्य नीतं महासुरः शिलया विदधे द्वारं चतुःपञ्चावशेषिताः तस्य तत्कर्म विज्ञाय कृष्णः शरणधः सतां गोपान्नयन्तं जग्राह वृकं हरिरिवौजसा स निजं रूपमास्ताय गिरीन्द्रसदृशं बलि इच्छन् विमोक्तुमात्मानं नाशग्नोद्ग्रगणातुरः तं निगृह्याच्युतो दोर्भ्यां पातयित्वा महीतले पश्यतां दिवि देवानां पशुमारम् अमारयत् गुहापिधानं निर्भिद्य गोपान् निस्सार्य कृच्छ्रतः स्तूयमानः सुरैर्गोपैः प्रविवेश स्वगोकुलम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे व्योमासुरवधो नाम 37 अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द ॐ श्रीगुरुभ्यो नमः इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 38 श्रीशुक उवाच अक्रूरोऽपि च तां रात्रिं मधुपुर्यां महामतिः उषित्वा रथमास्ताय प्रययौ नन्दगोकुलं गच्छन् पतिमहाभागो भगवत्यम्बुजीक्षणे भक्तिं परामुपगत एवमेतद् चिन्तयत् किं मया चरितं भद्रं किं तप्तं परमं तपः किं वाताप्यर्हते दत्तं यद्रक्ष्याम्यद्य केशवम् ममैतद् दुर्लभं मन्ये उत्तमश्लोकदर्शनं विषयात्मनो यथा ब्रह्म कीर्तनं शूद्रजन्मनः मैवं ममादमस्यापि
स्यादेवाच्युतदर्शनं ह्रियमाणः कालनद्या क्वचिदत्रति कश्चन ममाध्यामङ्गलं नष्टं फलवांश्चैव मे भवः यन्नमस्ये भगवतो योगिव्येयाङ्घ्रिपङ्कजं कंसो बताध्याकृतमेत्यनुग्रहं द्रक्ष्येऽङ्घ्रिपद्मं प्रहितो मुना हरेः कृतावतारस्य दुरत्ययं तमः पूर्वेत्तरण्यन्नकमण्डलत्विषा यदर्चितं ब्रह्म भवादिभिः सुरैः श्रिया च देव्या मुनिभिः स सात्वतैः गोचारणायानुचरैश्चरध्वनि यद्गोपिकानां कुचकुङ्कुमाङ्कितं द्रक्ष्यामि नूनं सुकपोलनासिकं स्मितावलोकारुणकञ्चलोचनं मुखं मुकुन्दस्य गुडालकावृतं प्रदक्षिणं मे प्रचरन्ति वै मृगाः अप्यद्य विष्णोर्मनुजत्वमीयुषो भारावताराय भुवो निजेच्छया लावण्यदाम्नो भवितोपलम्भनं मह्यं न स्यात् फलमञ्जसादृशः ययीक्षिताहं रहितोऽप्यसत्सतोः स्वतेजसा पास्ततमोऽभिधाभ्रमः स्वमाययात्मन् रचितैस्तदीक्षया प्राणाक्षदीभिः सदनेष्वभीयते यस्याखिलामिवहभिः सुमङ्गलैः वाचो विमिश्रा गुणकर्मजन्मभिः प्राणन्ति शुम्भन्ति पुनन्ति वै जगत् यास्तद्विरक्ता शवशोभनामताः स चावतीर्णः किल सात्वतान्वये स्वसेतुपालामरवर्यशर्मकृत् यशो वितन्वन् व्रज आस्त ईश्वरो गायन्ति देवाय दशेषमङ्गलम् तं त्वध्यनूनं महतां गतिं गुरुं त्रैलोक्यकान्तं दृशिमन्महोत्सवं रूपं दधानं श्रिययीप्सितास्पदं द्रक्ष्ये ममासन्नुषसः सुदर्शनाः अतावरूढः सपदीशयो रतात् प्रदानपुंसोश्चरणं स्वलब्धये धिया धृतं योगिभिरप्यगं ध्रुवं नमस्य आभ्यां च सखिन्वनौकसः अप्यङ्घ्रिमूले पतितस्य मे विभुः शिरस्य दास्यन्निजहस्तपङ्कजं दत्ताभयं कालभुजङ्गरं हसा प्रोज्वेजितानां शरणैषिणां नृणां समर्हणं यत्र निधाय कौशिकः तथा बलिश्चापजगत्त्रयेन्द्रतां यद्वा विहारे व्रजयोषितां श्रमं स्पर्शेन सौगन्धिकगन्ध्यपानुतत् न मय्युपैष्यज्ञरिबुद्धिमच्युतः कंसस्य धूतः प्रहितोऽपि विश्वदृक् ये अन्तर्बहिश्चेतस एतदीहितं क्षेत्रज्ञईक्षज्ञमलेन चक्षुषा अप्यङ्घ्रिमूले वहितं कृताञ्जलिं मां येक्षिता सस्मितमार्द्रया दृशा सपद्यबद्वस्त समस्तकिल्बिषो वोढामुदं वीतविशङ्क ऊर्जितां सुहृत्तमं ज्ञातिमनन्यदैवतं दोर्भ्यां बृहद्भ्यां परिरप्स्यते तमाम् आत्मा हि तीर्ति क्रियते तदैव मे बन्धश्च कर्मात्मक उच्छ्वसित्यतः लब्धाङ्गसङ्गं प्रणतं कृताञ्जलिं मां वक्ष्यते अक्रूरततेत्युरुश्रवाः तथा वयं जन्मभृतो महीयसा नैवादृतो योऽधिगमुष्य जन्म तत् न तस्य कश्चिद्दयितः सुहृत्तमो न चाप्रियो द्वेष्य उपेक्ष्य एव वा तथापि भक्तान् भजते यथा तथा सुरद्रुमा यद्वदुपाश्रितोऽर्थतः
किञ्चाग्रजेमावनतं यदूत्तमः स्मयन् परिष्वज्य गृहीतमञ्जलौ गृहं प्रवेश्याप्तसमस्तसत्कृतं सम्प्रक्ष्यते कंसकृतं स्वबन्धुषु। श्रीशुकौवाच इति सञ्चिन्तयन् कृष्णं श्वपल्कतनयो ध्वनि रतेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिं नृप पदानि तस्याखिल लोकपाल किरीटजुष्टामलपाधरेणोः ददर्श गोष्ठे क्षितिकौतुकानि विलक्षितान्यब्जयवाङ्कुशाद्यैः दद्दर्शनाह्लादविवृद्धसम्भ्रमः प्रेम्णोर्ध्वरोमाश्रुकलाकुलेक्षणः रथादवस्कन्धयसतेष्वचेष्टत प्रभोरमुण्यङ्घ्रिरजांस्यहो इति देहं वृतां यानर्तो हित्वा दम्बं भियं शुचं सन्देशाद्यो हरेर्लिङ्ग दर्शनश्रवणादिभिः ददर्श कृष्णं रामं च व्रजे गोदोहनं गतो पीतनीलाम्बरधरौ शरदम्बुरुहेक्षणौ किशोरौ श्यामलश्वेतौ श्रीनिकेतौ बृहद्भुजौ सुमुखौ सुन्दरवरौ बालद्विरदविक्रमौ ध्वजौ वज्राङ्कुशाम्बोजैः चिह्नितैरङ्घ्रिभिर्व्रजं शोभयन्तौ महात्मानौ आक्रोशस्मितेक्षणौ उदाररुचिरक्रीडौ स्रग्विणौ वनमालिनौ पुण्यगन्धानुलिप्ताङ्गौ स्नातौ विरजवाससौ प्रधानपुरुषावाद्यौ जगद्धेतु जगत्पति अवतीर्णौ जगद्ध्यर्थे स्वांशेन बलकेशवौ दिशो वितिमिराराजन् कुर्वाणौ प्रभया स्वया यथा मारकतः शैलो रौप्यश्च कनकाचितौ रथात्तूर्णमवप्लुत्य सोऽक्रूरस्नेहविह्वलः पपातचरणोपान्ति दण्डवद् रामकृष्णयोः भगवद्दर्शनाह्लाद बाष्पपर्याकुलेक्षणः पुलकाचिताङ्गौत्कण्ठ्यात् स्वाख्यानेनाशकन् नृप भगवान् स्तमभिप्रेत्य रताङ्गाङ्कितपाणिना परिरेभेभ्युपाकृष्य प्रीतः प्रणतवत्सलः सङ्कर्षणश्च प्रणतम् उपगुह्य महामनाः गृहीत्वा पाणिना पाणि अनयत्सानुजो गृहम् पृष्ट्वा तस्वागतं तस्मै निवेद्य च वरासनं प्रक्षाल्य विधिवत् पादौ मधुपर्कार्हणमाहरत् निवेद्य गां चातितये संवाह्य श्रान्तमादृतः अन्नं बहुगुणं मेध्यं श्रद्धयोपाहरद्विभुः तस्मै पुक्तवते प्रीत्या रामः परमधर्मवित् मुखवासैर्गन्धमाल्यैः परां प्रीतिं व्यधात् पुनः पप्रच्छ सत्कृतं नन्दः कथं स्तनिरनुग्रहे कंसे जीवति दाशार्ह सौनपालायिवावयः योऽवधीत् स्वस्वसुस्तोकान् क्रोशन्त्या असुतृप्कलः किं नु स्वित्तत्प्रजानां वः कुशलं विमृशामहे इत्थं सुनृतया वाचा नन्देन सुसभाजितः अक्रूरः परिपृष्टेन जहावध्वपरिश्रमम्। ओम तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरागमनं नाम 38 अध्यायः
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।